अथा गणपती अर्थावशी प्रारंभ। ओम नमस्ते गणपतीये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं तत्त्वमसि सत्यमसि अव्ययम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारः स्थितोऽसि नित्यं त्वं शक्तित्यात्मकः त्वं योगिनोऽधिष्ठाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वः गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादानुसन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशी प्रारंभ। ओम नमस्ते गणपतीये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं तत्त्वमसि सत्यमसि अव्ययम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत
इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपम् बिन्दुरुदरूपम् नादानुसन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो गणपतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपति अर्थावशिष्ट प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं रतोवश्मि सत्यवश्मि अवधमामम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तदर्शति सर्वं जगतं त्वयि लयमेषति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्यात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुदरूपं नादानुसन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो गणपतये
नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीची प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं रतवश्मि सत्यवश्मि अव्ययम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अवश्यतात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं ततो जायते सर्वं जगदं तदर्शति सर्वं जगदं त्वयि नैमिषति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्यात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वः गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुदरूपं नादानुसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धामलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीची प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं रतवश्मि सत्यवश्मि अव्ययम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अवश्यतात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं ततो जायते सर्वं जगदं तदर्शति सर्वं जगदं त्वयि नैमिषति सर्वं
जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्वदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधिष्ठाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुतरूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यातो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपति अर्थावशी प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं रतोऽस्मि सत्यमस्मि अव्यक्तमहम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तदक्षति सर्वं जगतं त्वयि लयमेषति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्वदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधिष्ठाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुतरूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषध्वजं
आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीची प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तदक्षति सर्वं जगतं त्वयि लयमेषति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादानुसन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी छन्दः श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीची प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं
ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण रुद्धम् एतत्त्वमनस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुद्धरूपं नादासन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमकुष्ठधारिणम् एकदन्तं चतुर्हस्तं पाशमकुष्ठधारिणम् रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यातो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। गणपति अर्थावशीति प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मनि नित्यं रतोऽस्मि सत्यमस्मि अव्यक्तमहम् अवक्तारम् अवशोक्तारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण रुद्धम् एतत्त्वमनस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुद्धरूपं नादासन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीति प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं तत्त्वमसि सत्यमसि अव्ययम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिषम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तदक्षति सर्वं जगतं त्वयि लयमेषति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारः स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुद्धरूपं नादानुसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी छन्दः श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीति प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं तत्त्वमसि सत्यमसि अव्ययम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिषम्
जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि नैमिषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वः गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुद्धरूपं नादानुसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवासं रक्तगन्धामलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपति अर्थावशिष्टि प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि नैमिषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वः गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुद्धरूपं नादानुसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं
पाशमाङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अघा गणपती अर्थावशी प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं ततो जायते सर्वं जगदं तदर्शति सर्वं जगदं त्वयि लयमेषति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुदरूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अघा गणपती अर्थावशी प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मसि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात्
अवहस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधिधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुदरूपं नादानुसन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी छन्दः श्री महागणपति देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धामलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यातो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपति अर्थावशीति प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं रतोवश्मि सत्यवश्मि अवत्वमामम् अवोक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुषामोषिष्यम् अपश्चात् अपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधिधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं
बिन्दुरुद्ररूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायी चंद्र श्री महागणपती देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुष्ठारिणम् एकदन्तं चतुर्हस्तं पाशमकुष्ठारिणम् रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीति प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मनि नित्यं रतोऽस्मि सत्यमस्मि अव्ययम् अवतारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिषम् अवश्यतात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारः स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधिष्ठाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुद्ररूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायी चंद्र श्री महागणपती देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुष्ठारिणम् एकदन्तं चतुर्हस्तं पाशमकुष्ठारिणम् रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपती अर्थावशीति प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि
तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं ततोऽस्मि सत्यमस्मि अव्ययम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तदक्षति सर्वं जगतं त्वयि लयमेषति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण रुद्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुद्धरूपं नादानुसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायिनी चन्द्र श्री महागणपति देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धामलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यातो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथ गणपति अर्थावशिष्ट प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं ततोऽस्मि सत्यमस्मि अव्ययम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तदक्षति सर्वं जगतं त्वयि लयमेषति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं
इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुद्ररूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायी चंद्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धामलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अथा गणपति अर्थावशिष्ट प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अपश्चात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयः त्वं चिन्मयः त्वम् आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं तदर्थति सर्वं जगतं त्वयि लयमेषति सर्वं जगतं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारः स्थितोऽसि नित्यं त्वं शक्तित्यात्मकः त्वं योगिनः दधाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुरुद्ररूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकृषि निश्चयदायी चंद्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धामलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये
नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अघा गणपती अर्थावशी प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवोक्तारम् अवशोक्तारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अवश्यतात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाग्पदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधिष्ठाति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुदरूपं नादानुसन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिचन्द्र श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः ब्रह्मपतये नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अघा गणपती अर्थावशी प्रारंभ। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मनि नित्यं तत्त्वमसि सत्यमसि अव्यक्तम् अवोक्तारम् अवशोक्तारम् अवदातारम् अवधातारम् अवाञ्छामोक्षिष्यम् अवश्यतात् अपुरस्तात् अवत्रातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मय त्वं आनन्दमय त्वं ब्रह्ममय त्वं सच्चिदानन्दद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं ततो जायते सर्वं जगदिदं तदक्षति सर्वं जगदिदं त्वयि लयमेषति सर्वं
जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाग्वदानि त्वं गुणत्रयातीत त्वं अवस्थात्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तिरात्मकः त्वं योगिनोऽधाति नित्यं त्वं ब्रह्म त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम गणादि पूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वार परतः अर्धे तुलसितं तारेण दग्धम् एतत्त्वमनस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादानुसन्धानं संहितासन्धि शैषा गणेशविद्या गणकृषि निश्चयदायिनी छन्दः श्री महागणपति देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषध्वजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवस्त्रं रक्तगन्धां लिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृज्यातो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो बृहस्पतये नमो गणपतये नमः बृहस्पतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो